गणेशपुराणम् उपासनाखण्ड तृतीयोऽध्यायः। सोमकान्तस्य पुत्रेभ्य उपदेशः आचारादिनिरूपणम्। सोतोवाच ततः उत्थाय राजा स गृहीत्वा दक्षिणे करे पुत्रं विवेश हर्म्याग्रं यत्र मन्त्रयते सदा। यत्र सिंहासनं दिव्यं काञ्चनं बहुरत्नयोक् मुक्ताप्रवालरचितं भाति शक्रपदं यथा। तत्रासतो पिता पुत्रो भातोद्वावप्यनेकधा प्रतिरत्नं गतो यस्मात् सुमदाय वृताविव। आचारं प्रथमं प्राह नीतिं नानाविधां नृपः पुत्राय करुणायुक्तो यशसे स्वकुलस्य च। सोमकान्त उवाच याममात्रा वसिष्ठायां निशायां जागृतः पुमान् त्यक्त्वा शय्यां शुचिस्थाने उपविश्य गुरुं स्मरेत्। देवतां चिन्तयित्वेष्टां प्रणमेत् स्तुतिपूर्वकं प्रार्थ्य पृथ्वीं क्षमस्वीति पादस्पर्शं जगन्मये। प्रातर्नमामि गणनाथम् अशेषहेतुं ब्रह्मादिदेववरदं सकलागमाढ्यं धर्मार्थकामफलदं जनमोक्षहेतुं वाचामगोचरमनादिम् अनन्तरूपम्। प्रातर्नमामि कमलापतिमुग्रवीर्यं नानावतारनिरतं निजरक्षणाय। क्षीराब्धिवासममराधीपबन्धुमीशं पापापहं रिपुहरं भवमुक्तिहेतुं। प्रातर्नमामि गिरिजापतिमिन्दुमौलिं व्याघ्राजिनामृतमुदस्तयं मनोजे। व्याघ्राजिनामृतमुदस्तयं मनोजे। नारायणेन्द्रवरदं सुरसिद्धजुष्टं सर्पांस्त्रिशूलडमरोद्धतं पुरारिं। प्रातर्नमामि दीननाथम् अघोपहारं गाढान्धकारहरमुत्तमलोकवन्द्यं। वेदत्रयात्मकमुदस्तसुरारिमायं वेदत्रयात्मकमुदस्तसुरारिमायं ज्ञानैकहेतुमुरुशक्तिं मुदारभावम्। प्रातर्नमामि गिरिजां भवभूतिहेतुं संसारसिन्धुपरपारकरीं त्रिनेत्राम्। तत्त्वादिकारणमुदस्तसुरारिमायां मायामयीं सुरमुनीन्द्रनुतां सुरेशीम्। एवमन्यां स संस्मृत्य देवान्मुनिगणांस्तथा एवमन्यांश्च संस्मृत्य देवान्मुनिगणांस्तथा मानसैरुपचारैश्च पूजयित्वा क्षमापयेत्। ततो गच्छेत् सोदपात्रो ग्रामस्य नैऋतीं दिशं मृदं गृहीत्वा सुश्वेतां ब्राह्मणक्षत्रियोरुणां वैश्यशूद्रौ तथा श्यामां ननदीतीरतखनेत् नोर्वरायन वल्मीकात्
ब्राह्मणागारत क्वचित्। तृणादीना चादयित्वा धरामूत्र पुरीशयोः कृत्वोत्सर्गं दिवारात्रा उदग्दक्षिणदिङ्मुखः आदौ गुदं प्रमृज्यैव तृणकाष्ठादीना नरः पञ्चवारं मृदाभिश्च क्षालयेत् तदनन्तरम् दशवारं वामहस्तं सप्तवारमुभौकराम् लिङ्गततैकवारं तु वामहस्तं त्रिवारतः मूत्रोत्सर्गे क्षालयीत द्वौकरौ च द्विवारतः पादौ सदैकवारं तु गृहस्थस्यैव मीरितम् प्रतवान् द्विगुणं कुर्यास्त्रिगुणं वनगोचरः यतिश्चतुर्गुणं कुर्यात् गात्रावर्धन्तु मौनवान् अर्धं पादं दिवारात्रौ शौचं स्त्रीशूद्र एव च तत आचम्य काष्ठं तु क्षीरकण्टकवृक्षयोः गृहीत्वा प्रार्थनापूर्वं दन्तान् जिह्वान् विशोधयेत् बलमोजो यशस्तिजः पशुबुद्धिधनानि च मेधां ब्रह्मधियं चैव त्वमेदिहि वनस्पते ततः शीतजलैः स्नानं कृत्वा मलहरं पुरा ततो मन्त्रैश्च गृह्योक्तैः सन्ध्योपास्थिं ततश्चरेत् जपं होमं च स्वाध्यायं तर्पणं देवपूजनं वैश्वदेवं तथातिथ्यं भोजनं द्विजसाक्षिकं पुराणश्रवणं दानं परनिन्दाविवर्जनम् परोपकारं कुर्याच्च द्रव्यप्राणवचोमृतैः परापकारं नो कुर्यात् आत्मस्तवनमेव च गुरुद्रोहं वेदनिन्दां नास्तिक्यं पापसेवनम् अभक्ष्यभक्षणं चैव परदारनिषेवणम् स्वदारवर्जनं चैव कुर्यात् ऋतुगतिं चरेत् मातापितृगुरूणां च गवां शुश्रूषणं सदा दीनान्धकृपणेभ्यश्च दद्यादन्नं सवस्त्रकं प्राणात्ययेऽपि सत्यस्य त्यागं नैव समाचरेत् ईश्वरानुग्रहो येषां साधूनां च प्रपालनम् अपराधानुसारेण धर्मशास्त्रं विलोक्य च पृष्ट्वा वा पण्डितान् दण्डं कुर्यान्नीति विशारदः विश्वासो यस्य नैव स्यात् तत्र नो विश्वसेत् क्वचित् विश्वस्तेत्यन्तविश्वासो न कर्तव्यो भूभूषत कृतवैरेथ विश्वस्ते कदापि न च विश्वसेत् षड्गुणानां प्रयोगेन वर्धयेत् राष्ट्रमात्मनः दानं स्वशक्त्या कुर्वीत क्षीणतामन्यथा व्रजेत् परे व्याकुलिते यानम् अधमं परिचक्षते चारदृष्टिर्दूतवक्त्र उद्यदण्डो नृपो भवेत् दण्डस्यैव भयाल्लोकाः स्वे स्वे धर्मे व्यवस्थिताः अन्यथा नियमो न स्यात् पारक्यं स्वीयमित्यदः अधमो यदि निन्देत स्तुभित यदि वा क्वचित् न
क्रुद्धेन्न च तुष्ये च किं तयापि च पूर्वापकारी यदि च पुनर्वा शरणं व्रजेत् पूर्वं च धनिको यस्यात् परिपाल्यः सदैव हि मन्त्रगुप्ते सदा कार्यात् तन्मूलं राज्यमुच्यते कामादि षड्रिपून् हित्वा ततोऽन्यान् विजयीत च वृत्तिच्छेदं प्रजोच्छेदं देवतोच्छेदमेव च आरामचैत्ययोश्छेदं न कुर्यान् नृपसत्तमः पर्वकाले ददेद्दानं यशसे त्यागमेव च न मित्रवञ्चनां कुर्यात् स्त्रीषु गोप्यं वदेन्न च ऋणत्वा ब्राह्मणं चैव पङ्कतो गां समुद्धरेत् अनृतं न वदेत् क्वापि सत्यं क्वापि न हापयेत् अमात्यानां प्रजानां च भृत्यानां चित्तहृद्भवेत् ब्राह्मणेभ्यो नमस्कुर्यात् देवताभ्यः सदैव च सूत उवाच इत्यन्यदपि शिक्षाप्य हेमकण्ठसुतं नृपः आचारं सह धर्मेण नीतिशास्त्रं यथा श्रुतं क्षेमं करं रूपवन्तं विद्याधीशं तथैव च आह्वयामास चामात्यान् स्वमुहूर्तं विलोक्य च सम्भारानुपकल्प्यैव नानास्थानगतान् नृपः ब्राह्मणन् वेदविदुषां यज्ञकर्मसु निष्ठितान् राज्ञोऽथ महतो राजपत्नीश्च सुहृदस्वकान् आह्वयामास नृपतिः श्रेणीमुख्यांश्च नागरान् अभिषेकावलोकय पुत्रस्य रिपुघातिनः गणेशं पूजयित्वेष्ट देवतां च यथाविधि वाचयित्वा स्वस्त्ययनं मातृपूजनपूर्वकं कृत्वाभ्युदयिकं श्राद्धं ब्राह्मणां तर्प्य चान्धसा कारयित्वा मन्त्रघोषैरभिषेकं सूतस्य सह उवाच सोमकान्तस्त्रीन् मन्त्रीमुख्यानीदं वचः राजोवाच ममायं सुत इत्येव ममात्या बुद्धिरस्त्वः भवतामेव हस्तेषु सुत एष निरूपितः ममानुशासनं यद्वत् कृतं नीतिविशारदैः तथास्य शासनं कार्यं श्रेणीमुख्यसमन्वितैः तथास्य शासनं कार्यं श्रेणीमुख्यसमन्वितैः इति श्रीगणेशपुराणे उपासनाखण्डे आचारादिनिरूपणं नाम तृतीयोऽध्यायः।